देव्याः भुक्तिमुक्त्यर्थसिद्धये। गार्ग्य उवाच सनत्कुमारमासीनं द्वादशादित्यसन्निभम् अपृच्छन् योगिनो भक्त्या योगिनामर्थसिद्धये। सर्वलौकिककर्मभ्यः विमुक्तानां हिताय वै भुक्तिमुक्तिप्रदं जप्या मनुब्रूहि दयानिधे। सनत्कुमार भगवन् सर्वज्ञो विशेषतः आस्तिक्यसिद्धये नृणां क्षिप्रं धर्मार्थसाधनम्। विद्यन्ति मानवाः सर्वे धनाभावेन केवलं सिद्ध्यन्ति धनिनोऽन्यस्य नैव धर्मार्थकामनाः। दारिद्र्यध्वंसिनी नाम केन विद्या प्रकीर्तिता केन वा ब्रह्मविद्याप्तिः केन मृत्युर्विनश्यति। सर्वासां सारभूतैका विद्यानां केन कीर्तिता। प्रत्यक्षं विद्धितां ब्रह्मं दामाचक्ष्वदयानिधे। सनत्कुमार उवाच साधुपृष्टं महाभागा सर्वलोकहितैषिणः। महता मेषधर्मश्च नान्येषामिति मे मतिः। ब्रह्मविष्णुमहादेव महेन्द्रादिमहात्मनः। सम्प्रोक्तं कथयाम्यद्य लक्ष्मीनामसहस्रकम्। यस्योच्चारणमात्रेण दारिद्र्यान् मुच्यते नरः। किं पुनस्तज्जपाचापि सर्वेष्टार्थानवाप्नुयात्। अस्य श्री लक्ष्मी दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य आनन्दकर्दमचिक्लीतेन्दिरासुदादयो महात्मानो महर्षयः अनिष्टुप्छन्दः विष्णुमाया शक्तिः महालक्ष्मी परादेवता। श्री महालक्ष्मी प्रसाद सिद्धिद्वारा सर्वेष्टार्थसिद्ध्यर्थे जपे पारायणे विनियोगः। ॐ श्रां अङ्गुष्ठाभ्यां नमः। ॐ श्रीं तर्जनीभ्यां नमः। ॐ श्रूं मध्यमाभ्यां नमः। ॐ श्रीं अनामिकाभ्यां नमः। ॐ श्रौं कनिष्ठिकाभ्यां नमः। ॐ श्रीः करतलकरपृष्ठाभ्यां नमः। ॐ श्रां हृदयाय नमः। ॐ श्रीं शिरसे स्वाहा। ॐ श्रूं शिखायै वषट्। ॐ श्रीं कवचाय हुं। ॐ श्रौं नेत्रत्रयाय वौषट्। ॐ श्रीं अस्त्राय फट्। ॐ भूर्भुवस्वरो दिग्बन्धः ध्यानं पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्मास्तां वन्दे पद्मामहर्निशं पूर्णेन्दुबिम्बवदनां रत्नाभरणभूषितं वरदाभयहस्ताभ्यां ध्याये चन्द्रसहोदरी। इच्छारूपां भगवतः सच्चिदानन्दरूपिणी सर्वज्ञां सर्वजननीं। मूलमन्त्रं जपित्वा यथाक्रमं देव्यैः समभ्यर्च्य ततश्चाम्भवी मुद्रया भूपत्ये लक्ष्यमनुसन्धाय सहस्रनामस्तोत्रं पठेत्। इक्षुशाल्यवशस्य फलाढ्ये पारिजाततरुशोभितमूले स्वर्णरत्नमणिमण्डपमध्ये चिन्तयेत् सकललोकधरित्री। श्यामां विचित्रां नवरत्नभूषितां चतुर्भुजां तुङ्गपयोधरान्वितां इन्दीवराक्षी नवशालिमञ्जरी शुकं दधानां विबुधां वदामहे। नित्यागतानन्दनित्यानन्दिनी जनरञ्जनी नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी महालक्ष्मीर्महाकाली महाकन्या सरस्वती भोगवैभवसन्धात्री भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी पुण्येका परमाशक्तिर्मातृका बीजरूपिणी नित्यानन्दा नित्यबोधा नादिनी जनमोदिनी सत्यप्रत्ययिनी चैव स्वप्रकाशात्मरूपिणी त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वाग्देवी च महारात्रि कालरात्रिस्त्रिलोचनी भद्रकाली कराली च महाकाली किलोत्तमा काली करालवक्त्रान्ता कामाक्षी कामदा शुभा चण्डिका चण्डरूपेशा चामुण्डा चक्रधारिणी त्रैलोक्यजननी देवी त्रैलोक्यविजयोत्तमा सिद्धलक्ष्मी क्रियालक्ष्मी मोक्षलक्ष्मी प्रसादिनी उमा भगवती दुर्गा चान्द्री दाक्षायणी शिवा प्रत्यङ्गिराधरा वेला लोकमाता हरिप्रिया पार्वती परमादेवी ब्रह्मविद्या प्रदायिनी अरूपा बहुरूपा च विरूपा विश्वरूपिणी पञ्चभूतात्मिका वाणी परा च परमात्मिका कालिका पञ्चिका वाग्मी हविप्रत्यधिदेवता देवमाता सुरेशाना वेदगर्भा औम्बिका संख्या जाति क्रिया शक्तिः प्रकृतिर्मोहिनी यज्ञविद्या महाविद्या गुह्यविद्या विभावली ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी सहस्रादित्यसङ्काशा चन्द्रिका चन्द्ररूपिणी गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका शाङ्करी वैष्णवी ब्राह्मी सर्वदेव नमस्कृता सेव्य दुर्गा कुबेराक्षी करवीरनिवासिनी जया च विजया चैव जयन्ती चापराजिता कुब्जिका कालिका शास्त्री वीणा पुस्तकधारिणी सर्वज्ञशक्तिस्त्रीशक्तिः। शुद्धा सर्वपर्वतवासिनी वेदशास्त्रप्रमादेवी षडङ्गादिपदक्रमा शिवाधात्री शुभानन्दा यज्ञकर्मस्वरूपिणी व्रतिनी मेनका देवी ब्रह्माणी ब्रह्मचारिणी एकाक्षरपरा तारा भवबन्धविनाशिनी विश्वम्बरधरा धरा निराधराधिकस्तरा राकापूरमावास्या पूर्णिमानुमती शिनीवाली शिवावस्या वैश्वदेवी पिशङ्कुला पिप्पला च विशालाक्षी रक्षोऽग्नी वृष्टिकारिणी दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी शारदा शरसन्धाना सर्वशस्त्रस्वरूपिणी युद्धमध्यस्थिता देवी सर्वभूतप्रभञ्जनी अयुद्धायुद्धरूपा च शान्ता शान्तिस्वरूपिणी गंगा सरस्वती वेणी यमुना नर्मदा पदा समुद्रवसना वासा ब्रह्माण्ड श्रेणी मेखला पंचवक्त्रा दशभुजा शुद्धस्फटिक सन्निभा रक्ता कृष्णा सीता पीता सर्ववर्णा निरीश्वरी कालिका चक्रिका देवी सत्यातु स्थिता तरुणी वारुणी नारी ज्येष्ठा देवी सुरेश्वरी विश्वं वरधरा कर्त्री कलार्कलविभञ्जली संचारात्रिदिवाज्योत्स्ना कलाकाष्ठा निमेषिका उर्वी कात्यायनी शुभ्रा संसारार्णवतारिणी कपिला कीलिका शोका मल्लिका नवमल्लिका देविका नन्दिका शान्ता वञ्चिका भजवञ्चिका कौशिकी वैदिकी देवी सौरी रूपाधिका दिवा दिग्वस्त्रा नववस्त्रा च कन्यका कमलोद्भवा श्रीसौम्यलक्षणातीता दुर्गा सूत्रा प्रबोधिका श्रद्धा मेधा कृतिः प्रज्ञा धारणा कान्त्येव च श्रुतिस्मृतिर्धृतिर्धन्या भूतिरिष्टिर्मनीषिणी विरक्तिर्व्यापिनी माया सर्वमाया प्रभञ्जनी माहेन्द्री मन्त्रिणी सिंही चेन्द्रजालस्वरूपिणी अवस्थात्रय निर्मुक्ता गुणत्रय विवर्जिता ईशनत्रय निर्मुक्ता सर्वरोग विवर्जिता योगी योगी ध्यानान्तगम्या च योगध्यानपरायणा त्वयि शिखा विशेषज्ञा वेदान्तज्ञानरूपिणी भारती कमला भाषा पद्मा पद्मावती कृतिः गौतमी गोमती गौरी ईशाना हंसवाहिनी नारायणी। प्रभाधारा जाह्नवी शंकरात्मजा चित्रघंटा सुनंदा श्री मानवी मनुसंभवा स्तंभिनी क्षोभिणी मारी भ्रामिणी शत्रुमारिणी मोहिनी द्वेषिणी वीरा अघोरा रुद्ररूपिणी रुद्रैकादिशिनी पुण्या कल्याणी लाभकारिणी देवदुर्गा महादुर्गा स्वप्नदुर्गाष्टभैरवी सूर्यचन्द्राग्निरूपा च ग्रहनक्षत्ररूपिणी बिन्दुनादकलातीता बिन्दुनादकलात्मिका दशवायुजयाकारा कणा षोडश संयुता काश्यपी कमला देवी नादचक्रनिवासिनी मृडाधारा स्थिरा गुह्या देविका चक्ररूपिणी अविद्या शार्वरी भुजा जम्भासुरनिबर्हणि श्रीकाया श्रीकला शुभ्रा कर्म निर्मूलकारिणी आदिलक्ष्मीर्गुणाधारा पंचब्रह्मात्मिका परा श्रुतिर्ब्रह्ममुखावासा सर्वसम्पत्तिरूपिणी मृतसञ्जीविनी मैत्री कामिनी कामवर्जिता निर्वाणमार्गदा देवी हंसिनी कालिका क्षमा सपच्या गुणिनी भिन्ना निर्गुणा खण्डिता शुभा स्वामिनी वेदिनी शिक्षा शांवरी चक्रधारिणी दंडिनी मुंडिनी व्याघ्री शिखिनी सोमसंहति चिंतामणिश्चिदानंद पंचबाण प्रबोधिनी बाणश्रेणि सहस्राक्षी सहस्रभुज पादुका संध्याबलिस्ति संध्याक्षा ब्रह्माण्डमणिभूषणा वासवी वारुणी सेव्या कुलिकामन्तरञ्जनी जितप्राणस्वरूपा च कान्ता काम्यवरप्रदा मन्त्रब्राह्मणविद्यार्था नादरूपा हविष्पति अथर्वणी स्तुतिशून्या कल्पना वर्जिता सती सत्ता जातः प्रमामेया प्रमितिः प्राणदा गतिः अपर्णा पंचवर्णा च सर्वदा भुवनेश्वरी त्रैलोक्यमोहिनी विद्या सर्वभर्त्री क्षराक्षरा हिरण्यवर्णा करिणी सर्वोपद्रवनाशिनी कैवल्यपदवी रेखा सूर्यमण्डल संस्थिता सोममण्डल मध्यस्था वह्निमण्डल संस्थिता वायुमण्डल मध्यस्था व्योममण्डल संस्थिता चक्रिका चक्रमध्यस्था चक्रमार्ग प्रवर्तिनी कोकिलाकुल चक्रेशा सक्षतिः पंक्ति पावनी सर्वसिद्धान्त मार्गस्था षड्वर्णादर वर्जिता शतरुद्रहराहन्त्री सर्वसंहारकारिणी पुरुषा पौरुषी तुष्टिः सर्वतंत्र प्रसूतिका अर्धनारीश्वरी देवी सर्वविद्या प्रदायिनी भार्गवी याजुषी विद्या सर्वोपनिषदास्थिता। व्योमकेशाखिल प्राण पंचकोश विलक्षणा पंचकोशात्मिका प्रत्यक् पंच ब्रह्मात्मिका शिवा जगज्जरा जनित्री च पंचकर्ण प्रसूतिका वाग्देव्याभरणागारा सर्वकाम्यस्थिता स्थितिः अष्टादश चतुष्षष्टिः पीठिका विद्ययायुता कालिकाकर्षणश्यामा यक्षिणी किन्नरेश्वरी केतकी मल्लिका शोका वारागी धरणी ध्रुवा नारसिंही महोग्रास्या भक्तानामार्तिनाशिनी अंतर्बला स्थिरा लक्ष्मी जरामरणनाशिनी श्रीरञ्जिता महाकाया सोमसूर्याग्निलोचन हरिर्देव माता च अष्टपुत्राष्टयोगिनी अष्टप्रकृतिरष्टाष्टविभ्राजत्विकृताकृतिः दुर्भिक्षध्वंसिनी देवी सीता सत्या च रुक्मिणी ख्यातिजा भार्गवी देवी देवयानी तपस्विनी शाकम्बरी महाशोणा गरुडोपरि संस्थिता सिंहगा व्याघ्रगा देवी वायुगा च महाद्रिगा अकारादिक्षकारान्त सर्वविद्यादिदेवता मंत्रव्याख्यान निपुणा ज्योतिषशास्त्रैकलोचना इडा पिंगलिका मध्या सुषुम्ना ग्रन्थिभेदिनी कालचक्राश्रयोपेता कालचक्रस्वरूपिणी वैशारदी मतिश्रेष्ठा वरिष्ठा सर्वदीपिका वैनायकी वरारोहा श्रोणिवेला बहिर्वळि जम्भिनी जृंभिणी जृंभकारिणी गणकारिका शरणी चक्रिकान्ता सर्व व्याधि चिकित्सकी देवकी देव संकाशा वारिधि करुणाकरा शर्वरी सर्वसंपन्ना सर्वपाप प्रभञ्जनी एकमात्र द्विमात्रा च त्रिमात्रा च तथा परा अर्थमात्रा परा सूक्ष्मा सूक्ष्मार्थार्थ परा परा एकवीरा विशेषाक्षा षष्ठी देवी मनस्विनी नैष्क्रम्या निष्कलालोका ज्ञानकर्माधिका गुणा सबन्ध्वानन्द सन्दोहं व्योमकारा निरूपिता गज्जपत्यात्मिका वाणी सर्वालंकार संयुता साधुबंध पदन्यासा सर्वौका घटिकावलिः षट्कर्मी कर्कशाकारा सर्वकर्म विवर्जिता आदित्यवर्णा चापर्णा कामिनी वररूपिणी ब्रह्माणी ब्रह्मसन्ताना वेदवागीश्वरी शिवा पुराणन्याय मीमांसा धर्मशास्त्रागमश्रुता सज्जो वेदवती सर्वाहंसी विद्याधिदेवता विश्वेश्वरी जगद्धात्री विश्वनिर्माणकारिणी वैदिकी वेदरूपा च कालिका कालरूपिणी नारायणी महादेवी सर्वतत्त्वप्रवर्तिनी हिरण्यवर्णरूपा च हिरण्यपदसंभवा। कैवल्यपदवी पुण्या कैवल्यज्ञानलक्षिता ब्रह्मसम्पत्तिरूपा च ब्रह्मसम्पत्तिकारिणी वारुणी वरुणाराध्या सर्वकर्मप्रवर्तिनी एकाक्षरपरायुक्ता सर्वदारिद्र्यभञ्जनी पाशाङ्कुशान्विता दिव्या वीणा व्याख्याक्ष सूत्रभृत् एकमूर्तिस्त्रयीमूर्तिर्मधुकैतभञ्जनी साङ्ख्या साङ्ख्यवती ज्वाला ज्वलन्ती कामरूपिणी जागृती सर्वसम्पत्तिः सुषुप्ता श्रेष्ठदायिनी कपालिनी महादंष्ट्रा भ्रुकुटी कुटिलानना सर्वावासा सुवासा च बृहत्सृष्टिश्च शक्वरी छन्दोगणप्रतिष्ठा च कल्माशी करुणात्मिका चक्षुष्पती महाघोषा खड्गजन्मधराशनिः शिल्पवैचित्र्यविद्योता सर्वतो भद्रवासिनी अचिन्त्यलक्षणाकारा सूत्रभाष्यनिबन्धना सर्ववेदार्थसम्पत्तिः सर्वशास्त्रार्थमातृका अकारादिक्षकारान्त सर्ववर्णकृतस्थला सर्वलक्ष्मी सदानन्दा सारविद्या सदाशिवा सर्वज्ञा सर्वशक्तिश्च खेचरी रूपगोच्छ्रिता अणिमादिगुणोपेता पराकाष्ठा परागतिः हंसयुक्तविमानस्था हंसारूढा शशिप्रभा भवानी वासनाशक्तिः आकृतिस्था अखिलाखिला तन्त्रहेतुर्विचित्राङ्गी व्योमगङ्गा विनोदिनी वर्षा च वार्षिका चैव अर्घ्यदुस्सामरूपिणी महानदी नदी पुण्या कन्यपुण्यगुणक्रिया समाधिगतलब्धार्था श्रोतव्या स्वप्रिया घृणा नामाक्षरपरा देवी उपसर्गनकाञ्चिता निपातोरुत्वजी जङ्घा मातृका मन्त्ररूपिणी आसीना च शयाना च तिष्ठन्ती भावनाधिका लक्ष्यलक्षणयोगाढ्या तादूप्यगणनाकृतिः एकरूपानेकरूपा चेन्दुरूपा तदाकृतिः समासतद्धिताकारा विभक्तिवचनात्मिका स्वाहाकारा स्वधाकारा श्रीप्रत्यर्थाङ्गनन्दिनी गम्भीरा गहना गुह्या योनिलिङ्गार्थधारिणी शेषवासुकि संसेव्या चपलावरवर्णिनी कारुण्याकार सम्पत्तिः कीलकन्मन्त्रकीलिका शक्तिबीजात्मिका सर्वमन्त्रेष्टाक्षयकामना आग्नेयी पार्थिवा आप्या वायव्या व्योमकेतन सत्यज्ञानात्मिकानन्द ब्राह्मी ब्रह्म सनातनी अविद्या वासना माया प्रकृतिः सर्वमोहिनी शक्तिर्धारणशक्तिश्च चिदधिशक्तिरूपिणी वक्त्रारुणा माया मरीचिर्मदमर्दिनी विराट् स्वाहा स्वधा शुद्धा। నిరుపాస్తి సుభక్తిగా నిరూపిత ద్వయీ విద్యా నిత్యానిత్యస్వరూపిణి వైరాజమార్గ సంచార సర్వసత్పథదర్శిని జాలంధరీ మృడానీ చ భవానీ భవభంజనీ త్రైకాలిక జ్ఞానతంతు త్రికాలజ్ఞానదాయిని నాదాతీతా స్మృతి ప్రజ్ఞా ధాత్రీ రూపా త్రిపుష్కరా పరాజితా విధానజ్ఞా విశేషిత గుణాత్మికా హిరణ్యకేశినీ హేమా బ్రహ్మసూత్ర విచక్షణా అసంఖ్యేయ పదార్థా చ స్వరవ్యంజన వైఖరీ మధుజిహ్వా మధుమతీ మధుమా సోదయా మధు మాధవీ చ మహాభాగా మేఘగంభీర నిస్వనా బ్రహ్మ విష్ణు మహేశాది జాతవ్యార్థ విశేషగా నాభౌవల్లిశిఖాకార లలాటే చంద్రసన్నిభా భ్రూమధ్యే భాస్కరాకార సర్వతారాకృతిర్హృది కృత్తికాదిభరణ్యంత నక్షత్రేష్ట్యర్చితోదయా గ్రహ విద్యాత్మికా జ్యోతిర్జ్యోతిర్విస్మృతి జీవికా బ్రహ్మాండగర్భిణీ బాలా సప్తావరణ దేవత వైరాజోత్తమ సామ్రాజ్య కుమార కుశలోదయా బగళా భ్రమరాంబాత శివదూతీ శివాత్మికా మేరు వింధ్యాధి సంస్థానా కాశ్మీర ప్రవాసిని యోగ నిద్రా మహానిద్రా వినిద్రా రాక్షసాశ్రిత సువర్ణదా మహాగంగా పంచాక్షా పంచసంహతి సుప్రజాతా సువీరా చ సుపోషా సుపతి శివా సుగృహా రక్తబీజాంత హతగంధర్పజీవికా సముద్ర వ్యోమ మధ్యస్థ సమబిందు సమాశ్రయా సౌభాగ్యరస జీవాతు సారాసార వివేక దృగ్ త్రివస్యాది సుపుష్టాంగా భారతీ భరతాశ్రిత నాద బ్రహ్మమయీ విద్యా జ్ఞాన బ్రహ్మమయీ పరా బ్రహ్మణాడీ నిరుక్తిశ్చ బ్రహ్మ కైవల్య సాధనా కాలకేయ మహాదార వీర్య విక్రమరూపిణీ బడబాగ్నిశిఖాపత్ర మహాకబలదర్పణ మహాభూత మహాదర్ప మహాసారా మహాక్రతు పంచభూత మహాగ్రాసా పంచభూతాధిదేవత సర్వప్రమాణా సంపత్తి సర్వరోగ ప్రతిక్రియా బ్రహ్మాండాంతర్బహిర్వ్యాప్త విష్ణువక్షో విభూషణీ శాంకరీ విధివక్రస్థా ప్రవరావరహేతుకీ హేమమాలా శిఖామాలా శిఖా పంచలోచనా సర్వాగమ సదాచార మర్యాదా జాతు భంజనీ పుణ్యశ్లోక ప్రబంధాఢ్యా సర్వాంతర్యామి రూపిణి సామగాన సమారాధ్యా శ్రోతృకర్ణ రసాయనా జీవలోకైక జీవాతు భద్రోదార విలోకనా తటిత్కోటిల సత్కాంతిస్తరుణీ హరిసుందరీ మీననేత్రాదసేంద్రాక్షీ విశాలాక్షీ సుమంగళా. सर्वमङ्गलसम्पन्ना साक्षान्मङ्गलदेवता। देहर्दीपिका दीप्तिः जिह्वपापप्रणाशिनी अर्धचन्द्रोल्लसद्दंष्ट्रा यज्ञवाटिविलासिनी। महादुर्गा महोत्साह महादेव बलोदया ढाकिनीभ्या शाकिनीभ्या हाकिनीभ्या समस्तजुडु निरङ्कुशा नागवल्या षडाधाराधिदेवता भुवनज्ञाननिश्रेणि भुवनाकारवल्लरी शाश्वती शाश्वताकारा लोकानुग्रहकारिणी सारसी मानसी हंसी हंसलोकप्रदायिनी चिन्मुद्रालङ्कृतकरा कोटिसूर्यसमप्रभा सुखप्राणशिरोरेखा सददुष्टप्रदायिनी सर्वसाङ्कर्यदोषघ्नी ग्रहोपद्रवनाशिनी क्षुद्रजन्तुभयघ्नी च विषरोगादिभञ्जनी सदा शान्ता सदा शुद्धा गृहच्छिद्रनिवारिणी कलिदोषप्रशमनी कोलाहलपुरस्थिता गौरी लाक्षणिकी भुक्षा जघन्या कृतिवर्जिता महाया विद्या मूलभूता वासवी विष्णुचेतना वादिनी वसुरूपा च वसुरत्नपरिच्छदा छान्दसी चन्द्रहृदया मन्दस्वच्छन्दभैरवी वनमाला वैजयन्ती पञ्चदिव्यायुधात्मिका पीताम्बरमयी चञ्चत्कौस्तुभाहरिकामिनी नित्या तच्छा रमा रामा रमणी मृत्युभञ्जनी ज्येष्ठा काष्ठा धनिष्ठान्ता शराङ्गी निर्गुणप्रिया मैत्रेयी मित्रविन्दा च शेष्यशेषकलाशया वाराणसी वासलब्धाचार्या वर्तजनस्तुता जगदुत्पत्ति संस्थान संहारत्रयकारण मदं वा विष्णु सर्वस्ता नमस्तेऽस्तु महेश्वरी नमस्ते सर्वलोकानां जननी पुण्यमूर्तये। सिद्धलक्ष्मीर्महाकाली महालक्ष्मीर्नमोऽस्तु ते। सज्जो जातादि पञ्चाग्निरूपा पञ्चकपञ्चका यन्त्रलक्ष्मीर्भवत्यादिर्याद्याद्येते नमो नमः। सृष्ट्यादिकारणाकारा वितता दोषवर्जिते जगल्लक्ष्मीर्जगन्माता विष्णुपत्नी नमोऽस्तु ते। नवकोटिमहाशक्तिः समुपास्य पदाम्बुजे कनत्सौवर्णरत्नाढ्य सर्वाभरणभूषिते अनन्तनित्यमहिषी प्रपञ्चेश्वरनायकी अत्युच्छितपदान्तस्ते परमव्योमनायकी नाकपृष्ठगताराध्ये विष्णुलोकविलासिनी वैकुण्ठराजमहिषी श्रीरङ्गनगराश्रिते रङ्गनायकि भूपुत्री कृष्णे वरदवल्लभे कोटिब्रह्मादिसंसेव्ये कोटिरुद्राधिकीर्तिते मातुलुङ्गमजङ्केतं सौवर्णचषकं तथा पद्मध्वजं पूर्णकुम्भं क्षीरं च वरदाभये पाशमङ्कुशशङ्खं चक्रं शूलं कृपालिकां धनुर्बाणौ च अक्षमालां चिन्मुद्रामपि बिभ्रतिम् अष्टादशभुजे लक्ष्मी। महाष्टादश पीठिके भूमिनीलादि संसेव्ये स्वामी चित्तानुवर्तिनी पद्मी पद्मालये पद्मपूर्णकुम्भाभिषेचिते इंदिरेन्दिराभाक्षी क्षीरसागर कन्यके भार्गवीत्वं स्वतन्त्रेच्छा वशीकृत जगत्पति मंगला मंगलानां त्वं देवतानां च देवता त्वमुत्तमोत्तमानां च त्वं श्रेयः परमामृता धनधान्याभिवृद्धिश्च सार्वभौम सुखोच्छ्रया आन्दोलिकादि सौभाग्या मत्ते भारि महोदया पुत्रपौत्राभिवृद्धिश्च विद्यामोघबलाधिका आयुरारोग्य संपत्तिः अष्टैश्वर्यं त्वमेव हि परमेश विभूतिश्च सूक्ष्मात् सूक्ष्मतरागतिः सदयापांग संदत्त ब्रह्मेन्द्रादिपदस्थितिः अव्यागत महाभाग्या त्वमेवाक्षोभ्य विक्रमा समन्वया वेदनादनामनिरोधात्वमेव हि निःश्रेयसपद प्राप्ति साधना फलरूपिणी श्रीमन्त्रराजराज्ञी च श्रीविद्या क्षेमकारिणी श्रीं बीजजपसन्तुष्टा ऐं ह्रीं श्रीं बीजपालिका प्रपत्तिमार्गसुलभा विष्णुप्रथमकिङ्करी क्लीङ्कारार्थ सावित्री सौमङ्गल्याधिदेवता श्रीषोडशाक्षरी विद्या श्रीयन्त्रपुरवासिनी सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। पुनः पुनर्नमस्तेऽस्तु साष्टाङ्गसुयुतं पुनः। सनत्कुमार उवाच एवं स्तुता महालक्ष्मीर्ब्रह्मरुद्रादिभिः सुरैः समर्चितारैर्देवैश्च निःसत्त्वैर्भोगवर्जितैः ज्येष्ठादुष्टैश्च निःश्रीकैः संसारात् स्वपरायणैः विष्णुपत्नी ददौ तेषां दर्शनं दृष्टिदर्पणम् शरत्पूर्णेन्दुकोट्यापदबलापाङ्गवीक्षणैः सर्वां सत्त्व समाविष्टां चक्रे हृष्टा वरं ददौ। महालक्ष्मीः उवाच नाम्नां साष्टसहस्रं मे प्रमादाद्वापि यस्य कृत् कीर्तयेत्तत्कले सत्यं वसाम्या चन्द्रतारकं किं पुनर्नियमाज्ञप्तुः मदेकशरणस्य च मातृवत्सानुकम्पाकं पोषकी स्यामखर्निशं मन्नामस्मरतां लोके दुर्लभं नास्ति चिन्तितम्। मत्प्रसादेन सर्वेऽपि सर्वेष्टार्थमवाप्स्यथ लुप्तवैस्तवधर्मस्य मद्व्रतेष्वसकीर्तिनम् भक्तिप्रपत्तिहीनस्य वन्द्यो नाम्नां जरापि मे। तस्मादवस्तन्तैर्दोषैः विहीनाः पापवर्जितः जपेत्साष्टसहस्रं मे नाम्नां प्रत्यहमादरात्। साक्षादलक्ष्मी पुत्रोऽपि दुर्भाग्योऽप्यलसोऽपि वा अप्रयत्नोऽपि मूढोऽपि विकलः परितोऽपि वा आवशात् प्राप्नुयात् भाग्यं। मत्प्रसादेन केवलम् स्पृहेयमचिराद्देवाः वरदानाय जापिनः। ददामि सर्वमिष्टार्थं लक्ष्मीति स्मरतां ध्रुवम्। सनत्कुमार उवाच इत्युक्त्वान्तर्दधे लक्ष्मीः वैष्णवी भगवत्कला इष्टापूर्तं च सुकृतं भागधेयं च चिन्तितं स्वं स्वं स्थानं च भोगं च विजयं लेभिरे सुराः। तदेतत् प्रवदाम्यद्य लक्ष्मीनाम सहस्रकम् योगिनः पठितः क्षिप्रं चिन्तितार्था नवाप्स्यथ। गार्ग्य उवाच सनत्कुमार योगीन्द्र इत्युक्त्वा सदयानिधिः अनुग्राह्ययौ क्षिप्रं तांश्च द्वादश योगिनः। तस्मादेतत् रहस्यं च गोप्यं जप्यं प्रयत्नतः। अष्टम्यां च चतुर्दश्यां नवम्यां भृगुवासरे पौर्णमास्याममायां च सर्वकाले विशेषतः। जपेद्वा नित्यकार्येषु सर्वान् कामानवाप्नुयात्। इति श्रीस्कान्देय पुराणे सनत्कुमार संहितायां लक्ष्मीसहस्रनामस्तोत्रं सम्पूर्णम्। Mm-hmm.